श्री शिवाय नमस्तुभ्यं, हर हर महादेव। मास के पवित्र पावन अवसर पर आप और हम ऑनलाइन अभिषेक की इस पवित्र बेला में आज अधिक मास की शिवरात्रि की सभी को बधाई और सुंदर पार्थिव शिवलिंग अभिषेक प्रारंभ हो रहा है। आप और हमारे जीवन का ये आनंदमय पल जो भगवान शंकर के साथ में शिव जी के प्रदोष काल के अंतर्गत बड़े भाव के साथ में पार्थिव शिवलिंग पूजन प्रारंभ हो रहा है। सभी लोग आनंद के साथ करेंगे। जो 3 गोल सुपारी आपको बताई हैं उसमें से 2 गोल सुपारी के गणेश और गोरा यहाँ बनाए गए हैं। पार्थिव शिवलिंग का निर्माण किया गया है। अब ब्राह्मण देवता के द्वारा पार्थिव पूजन प्रारंभ होगा और आप और हम मंत्रिमंडल से भी मंत्री जी यहाँ पर मौजूद हैं, श्री दयाशंकर जी, वो भी अभिषेक करेंगे साथ में और आप और हम सब अपने अपने घरों में रहकर अभिषेक प्रारंभ करेंगे। श्री शिवाय नमस्तु। बोल गजानंद गणपति महाराज की जय, उमापति महादेव की जय, सदगुरुदेव भगवान की जय। हाथ जोड़ लीजिएगा। हाथ जोड़ करके कुल देवी देवताओं का स्मरण करें। गुरु मंत्र का जाप करिएगा। ओम मंगलम भगवान विष्णु मंगलम गरुड़ध्वजा मंगलम पुंडरीकाक्ष मंगलाय तनो हरि मंगलम भगवान शंभो मंगलम भगवध्वजा मंगलम पार्वतीनाथ मंगलाय तनोहर। सर्वमंगल्य मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। अथ पवित्रीकरणम। अपने बाएं हाथ में जल लेकर के सीधे हाथ से अपने ऊपर जल का मार्जन करें। ओम अपवित्रः पवित्रो वा सर्वावस्थांगतोऽपि वा यः स्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरा शुचि। पुण्डरीकाक्षः पुनातु पुण्डरीकाक्षः पुनातु पुण्डरीकाक्षः पुनातु माम्। दीपकं प्रज्वाल्य। आपके पास में एक दीपक होगा घी का, उसको आग्नेय कोण में अक्षत के ऊपर स्थापित करके प्रज्वलित कर दीजिएगा। ओम चंद्रमा मनसो जात चक्षुः सूर्यो अजायत श्रोत्राद्वायुष प्राणश मुखादग्निरजायत। दीपस्तदेवताभ्यो नमो नमः। तिराचमनम। अपने बाएं हाथ से सीधे हाथ में 3 बार जल लेकर के पी लीजिएगा। ओम केशवाय नमः स्वाहा। ओम माधवाय नमः स्वाहा। ओम नारायणाय नमः स्वाहा। एक आचमनी जल लेकर के हाथ धो लीजिएगा। ऋषिकेशाय गोविंदाय हस्तौ प्रक्षालनम। पुनः एक आचमनी जल रखिएगा अपने हाथ में। ओम पृथ्वीति मंत्रस्य मेरु पृष्ठसे सुतलं छन्दः कूर्मो देवता भद्रकर्णे विनियोगः। सामने आसन के छोड़ दीजिएगा। एक पुष्प में गंधाक्षत लगा करके आसन के सामने पृथ्वी पर चढ़ाएं। ओम पृथ्वी त्वया धृता लोका देवी त्वं वृष्णा धृता त्वं च धारय मां देवी पवित्रं पृथिव्यै नमः। धार शक्तिर्मा भूम्यै नमः। वसुंधरायै नमो नमः। पवित्री धारणम। अपने सीधे हाथ की दाएं हाथ की अनामिका उंगली में स्वर्ण की, रजत की अथवा कुश की या दूर्वा की पवित्री बना करके धारण कर लेवें। ओम पवित्रेस्तो वैष्णव्यो सवितुर्वः वृषभोत्पुनाचित्रेण पवित्रेण सूर्यसरस्विभिः तस्य ते पवित्रपते पुनीतचकेयं शिखाबंधनम। पुरुष वर्ग अपनी शिखा में गठान लगा लीजिएगा। शिखा को स्पर्श करेंगे। माताएं सभी हाथ जोड़ें। ओम मानस्तो के तनये मानयायुखे मानो गोखमानो स्वे कुरीरकः मानो वीरानुद्रभामिनो भवामहे। हस्तौ प्रक्षालनम। एक आचमनी जल से हाथ धो लीजिएगा। यजमान भाले स्वस्ति तिलकम। ओम सुचक्षा अहमक्षीभ्यां भूयासकुं सुवर्चा मुखेन सुसुकर्णाभ्यां भूयासम्मा। हस्तौ गंधाक्षतं गृहीत्वा अपने सीधे हाथ में अक्षत पुष्प ले लीजिएगा। अक्षत पुष्प लेकर के कुल देवी देवताओं का स्मरण करें। गुरु मंत्र का जाप करें। स्वस्ति वाचन मंगल मंत्रों को श्रवण करें। हरिः ॐ my ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु प्रगतस्वामरुतः वृष्णिमातरः सुवञ्जावानो विदथे कुजग्मयः अग्निर्जवामनवः सूरचक्षसो विश्वेनो देवाय वदा गमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभृजयत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनो प्रभ्यसेमहि देवहितं यदायुः सतमिन्नु शरदो वन्ति देवा तत्र न जगराज जरसन्तनूनां वा पुत्रासो यत्र पितरो भवन्ति मानो मध्यारीरकथायुर्गन्धोः अतितृत्यौरतिथिरन्तरक्षमतिर्माता स पिता स पुत्रः विश्वे देवा अतिथिः पञ्चजना आदितृजातमदितृजनित्वं माद्योः शान्तिरन्तरिक्षकुं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवा शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो वयन्नः पशुभ्यः सुशान्तर्भवतो सर्वारिष्टशान्तर्भवतो सकल उपद्रव सुशान्तर्भवतो अविघ्नमस्तु श्रीमन्महागणाधिपतये नमो नमः। गणेश जी महाराज के चरणों में चढ़ा दीजिएगा। अपने बाएं हाथ में अक्षत रखें, सीधे हाथ से नमः बोलते हुए, नमस्कार करते हुए, प्रणाम करते हुए दो दो अक्षत के दाने गणेश जी महाराज के चरणों में चढ़ाएं। ओम श्रीमन्महागणाधिपतये ओम लक्ष्मीनारायणाभ्याम ओम उमामहेश्वराभ्याम ओम वाणी हिरण्यगर्भाभ्याम ओम सची पुरंदराभ्याम ओम माता पितृचरण कमलेभ्यो ओम इष्ट देवी देवताभ्यो ओम कुल देवी देवताभ्यो ओम ग्राम देवी देवताभ्यो ओम स्थान देवी देवताभ्यो ओम वास्तु देवताभ्यो ओम सर्वेभ्यो देवेभ्यो ओम सर्वेभ्यो ब्राह्मणेभ्यो ओम सर्वेभ्यो तीर्थेभ्यो ओम सर्वेभ्यो सागरेभ्यो ओम सर्वेभ्यो पर्वतेभ्यो ओम महर्षि याज्ञवल्क्यऋषिभ्यो ओम परमेष्टि गुरुचरण कमलेभ्यो ओम महामृत्युंजय रुद्र देवताभ्यो ओम लक्ष्मी नारायण देवताभ्यो। सीधे हाथ में रखिएगा। रिद्धि बुद्धि सिद्धि सहिताय एतत् कर्म प्रधानाय सांगाय सपरिवाराय सायुधाय सशक्तिकाय सवाहिनाय श्रीमन्महागणाधिपतये नमो नमः। सब छोड़ दीजिएगा, हाथ जोड़ें। हाथ जोड़ करके गंगणपते नमः मंत्र का जाप करें। ओम सुमुखश्चैकदन्तश्च कपिलो गजकर्णका लम्बोदरश्च विकटो विघ्ननाथो विनायक धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजानना द्वादशैतानि नामानि यापणे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे नर्गमे तथा ग्रामे सङ्कटस्यैव विघ्नस्तस्य न जायते। सुकलाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। अभीप्सितार्थ सिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहर तस्मै गणाधिपतये नमः। सर्वमङ्गल्य माङ्गल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोऽस्तुते। सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम्। तेषां हृदयस्थो भगवान् मङ्गलाय स्तनो हरिः। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मे पदे देन्द्रगमस्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः। तेषामिन्द्रिवरश्यामो हृदयस्थो न जनार्दनः। यत्र योगेश्वरा कृष्णो यत्र पार्थो धनुर्धरः। तत्र शिवजयोर्भूते ध्रुवाणि तिरुमतिर्मम। अनन्याश्चिन्तयन्तो मां ये जना पर्युपासते। तेषां नित्यामयुक्तानां योगक्षेमं वहाम्यहम्। स्मृते सकलकल्याणं भाजनं यत्र जायते। पुरुषं तमजं नित्यं भजामि शरणं भजे। सर्वेष्वारम्भ कार्येषु त्र्यस्त्री भुवनेश्वरा। देवादिशत्रुना सत्यं ब्रह्मेशान जनार्दन। विश्वे सम्माधवं दुण्डिं दण्डपाणिं च भैरवं। वन्दे काशीं गुहां गङ्गा भवानी मणिकर्णिका। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा। सर्वगणं गुरवे देवा सर्वकार्येषु सर्वदा। विनायकं गुरुं भानुं ब्रह्म विष्णु महेश्वरा। सरस्वती। सरस्वती प्रणम्यादौ सर्वकार्यार्थसिद्धये। अंजनी गर्भसंभूतं कपीन्द्रो सचिवत्तमं रामप्रियं नमस्तुभ्यां हनुमद रक्ष सर्वदा। श्रीमन्महागणाधिपतये नमो नमः। अथ संकल्पः। सभी लोग संकल्प लेंगे। हाथ में अक्षत, पुष्प, द्रव्य दक्षिणा, गोल सुपारी, 3 आचमनी जल अपने सीधे हाथ में रखेंगे। एक बार ओम, 3 बार विष्णु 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 भगवान नाम उच्चारण करें। ओम तिथिर्विष्णुस्तथा वारो नक्षत्रं विष्णुरेव च योगस्य करणं विष्णु सर्वं विष्णुमयं जगत्। ओम विष्णुर्विष्णुर्विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णोराज्ञाः प्रवर्तमानस्य श्री ब्राह्मणोन्नी द्वितीय प्रार्धे श्री श्वेतवाराह कल्पे वैवस्वत मन्वन्तरे अष्टाविंशतितमे युगे कलियुगे कलिप्रथमचरणे भूर्लोके जम्बूद्वीपे भरतखंडे भरतवर्षे आर्यावर्तैकदेशान्तर्गत ब्रह्मवर्तैकदेशे उत्तरप्रदेशे बलिया मंडलान्तर्गत बलिया नामने नगरे श्री देवतानां देव ब्राह्मणानां सन्निधौ श्रीमन्नृपति वीर विक्रमादित्य समयतः 2सहस्राधिकत्रयोत्तराशीति सकः 21 शताधिक 48 संख्या परिमिते प्रवर्तमान संवत्सरे प्रभवादि षष्ठी संवत्सराणां मध्ये रौद्रनाम संवत्सरे श्री सूर्य उत्तरायणे ग्रीष्म ऋतौ अधिक ज्येष्ठ मासे कृष्ण पक्षे त्रयोदशम्याम उपरान्ते चतुर्दशम्याम शुभ पुण्यतिथौ शनिवासरे कृत्तिका नामनी नक्षत्रे सुकर्मा उपरान्ते धृति योगे बलिजकर्णे वृषराशि स्थिते श्री चंद्रे वृषराशि स्थिते श्री सूर्ये कर्क राशि स्थिते देवगुरौ शेषेषु ग्रहेषु यथा यथा राशि स्थान स्थितेषु सत्सु एवं ग्रह गुणगण विशेषण विशिष्टायां शुभ पुण्यतिथौ अमुक गोत्रः। अपना गोत्र उच्चारण करेंगे, अपने नाम का उच्चारण करें। नामः गोत्रः शर्मणः ब्रह्मणः गुप्तस्य वा सपरिवारस्य मम आत्मनः श्रुति स्मृति पुराणोक्त पुण्य फल प्राप्त्यर्थम मम ऐश्वर्यादि अभिवृद्ध्यर्थम अप्राप्त लक्ष्मी प्राप्त्यर्थम प्राप्त लक्ष्म्यास चिरकाल संरक्षणार्थम सकल मन ईप्सित कामना संसिद्ध्यर्थम लोके वा सभायां राजद्वारे वा सर्वत्र यशो विजय लाभादि प्राप्त्यर्थम समस्त भय व्याधि जरा पीड़ा मृत्यु परिहार द्वारा आयु आरोग्य ऐश्वर्य आदि अभिवृद्ध्यर्थम तथा च मम जन्मराशि शकासाध्ये केचिद विरुद्ध चतुर्थ अष्टम द्वादश स्थान स्थित क्रूर ग्रहास्तैः सूचितम सूचिस्मानञ्च यत् सर्वारिष्ट तद्विनाश द्वारा सर्वदा तृतीय एकादश स्थान स्थित वच्छुभ फल प्राप्त्यर्थम पुत्र पौत्रादि संततिर विच्छिन्नं वृद्ध्यर्थम आदित्यादि नवग्रह अनुकूलता सिद्ध्यर्थम इंद्रादि दशदिक्पाल प्रसन्नता सिद्ध्यर्थम आदिदैविक आदिभौतिक आध्यात्मिक त्रिविध तापोपशमनार्थम धर्म अर्थ काम मोक्ष फल प्राप्त्यर्थम यथा ज्ञानम यथा मिलित उपचार द्रव्यैः श्री पार्थवेश्वर रुद्रदेवता अभिषेकम पूजनम संकल्पः कर्महम करिष्ये। छोड़ दीजिएगा गणेश जी महाराज के चरणों में। एक आचमनी जल अपने सीधे हाथ में रखिएगा। तदंगत्वेन घंटार्चनम दीपार्चनंच गणपत्यादि देवतानां पूजनंच करिष्ये। छोड़ दीजिए गणेश जी महाराज के चरणों में। ओम जज्जाग्रतो दूरमुदैति दैवन्तदुषुप्तसद्धैवैति दूरङ्गमञ्ज्योतिकाञ्ज्योतिरेकान्तनमे मनः शिवसङ्कल्पमस्तु। संकल्पं सिद्धिरस्तु, संकल्पं समृद्धिरस्तु, अविघ्नमस्तु। आपके पास में जो कर्म पात्र है उसके जल में सभी तीर्थों का ध्यान आवाहन करेंगे। हाथ में अक्षत पुष्प ले लीजिएगा और कर्म पात्र के जल में सभी तीर्थों का ध्यान आवाहन करें। ओम तत्वाजामि ब्रह्मणा वन्दमान सदा शास्ते जजमानो हविर्भिः अहेडमानो वरुणेह गोदुर्सको समान्यायुः प्रमोखी। अस्मिन् कलशे वरुणाद्यावाहे देवताभ्यो नमः। सर्वोपचारार्थे गन्धाक्षतपुष्पाणिं समर्पयामि। उपरांतर्गतेन मत्समुद्रायां प्रदर्शयेत। मछली की मुद्रा बनाइएगा। धैन मुद्रायाम आच्छाद्य 8 बार बम बरुणाय नमः बोलेंगे। अपनी अनामिका उंगली को कर्म पात्र के जल से स्पर्श करें। ओम बम बरुणाय नमः, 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 बम बरुणाय नमो नमः। भूतापशरणम। अपने सीधे हाथ में अक्षत ले लीजिएगा। अपने ऊपर से दसों दिशाओं में उन अक्षतों को बिखेर देवें। ओम अपक्रामंत भूतानि वसाचा सर्वतो दशम सर्वेषाम अवरोधेन पूजा कर्म समाधि देवः आयांतो यातु धानापायांतो यजनम रक्षस्व पृथ्वी पूजनम। अक्षत पुष्प लीजिएगा, पृथ्वी मैया का पूजन करेंगे। ओम स्योना पृथिवीनो भवान् अक्षराणि वेशनी गच्छानः पृथिव्यै नमः, आधार शक्तिर्मा भूम्यै नमः, वसुंधराय नमः। सर्वोपचारार्थे जलगंधाक्षत पुष्पाणं समर्पयामि। पृथ्वी के सामने चढ़ा दीजिएगा। दोनों हाथों से पृथ्वी मैया को स्पर्श करके प्रणाम करें। ओम समुद्र वसने देवी पर्वतिष्ठित मंडिते विष्णुपत्न्यं नमस्तुभ्यं क्षमस्व मे। पुनः अक्षत पुष्प ले लीजिएगा। अक्षत पुष्प लेकर के आपके आग्नेय कोण में जो दीप नारायण भगवान प्रज्वलित हैं उनका पूजन करेंगे। ओम दीप ज्योतिर पर ब्रह्म दीप ज्योतिर जनार्दन दीपो हरतु मे पापम पूजा दीपं नमोस्तुते। घृतादि दीपेभ्यो नमः, दीपस्थ देवताभ्यो नमः। गंधाक्षत पुष्पाणं समर्पयामि। पुनः अक्षत पुष्प ले लीजिएगा। गरुड़ घंटी शंख नारायण भगवान का स्मरण करें। ओम आगमार्थं तु देवानां गमनार्थं तु रक्षसां घंटानादा प्रगरवेदा प्रश्चात् घंटा प्रबोधये। पाञ्चजन्याय विद्महे पावमानाय धीमहि तन्नो शङ्का प्रचोदयात्। घण्टस्थ गरुडाय नमः, शङ्कस्थ विष्णवे नमः। ध्यानार्थे आसनार्थे पूजनार्थे अक्षत पुष्पाणं समर्पयामि। पुनः अक्षत पुष्प ले लीजिएगा। अपने कुल देवी देवताओं का स्मरण करें। नर्मदा जी का स्मरण करिएगा। ओम नर्मदे तुम जगन माता नर्मदे तुम जगत पिता नर्मदे तुम जगद्धात्री नर्मदायै नमो नमः। जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। नर्मदा दिव्ये नमः, कुल दिव्ये नमः। ध्यानार्थे आसनार्थे पूजनार्थे अक्षत पुष्पाणं समर्पयामि। पुनः अक्षत पुष्प ले लीजिएगा। गणेश जी महाराज माता गौरी जी का ध्यान करें, आवाहन करें। हरि ओम my ओम गणानां त्वा गणपतिगुं गवामहे प्रियाणां त्वा प्रियपतिगुं गवामहे निधीनां त्वा निधिपतिगुं गवामहे वसो मम अहं जानि गर्भदमा त्वमजासि गर्भदं मायम्बे अम्बिकें बालिके न मानयति कश्चन सा षष्ठश्लोकः समुद्रिकां श्रीगणेशाम्बिकाभ्यां नमः। ध्यानार्थे आवाहनार्थे आसनार्थे अक्षतपुष्पाणं समर्पयामि। अपने दोनों हाथों से गणेश जी महाराज माता गौरी जी को स्पर्श करके उनकी प्रतिष्ठा करें। ओम मनो ज्योतिर्जगतामाजस्य बृहस्पतिर्यज्ञमिमन्तनो त्वरिटञ्जनकुं समिमन्तधातो विश्वे देवा प्रतिष्ठा सुप्रतिष्ठिता वरदो भवो स्वागतो वरदो भवो। बोलो गजानन गणपति महाराज की गौरी मैया की जय। बड़े भाव से प्रेम से आनंद के साथ में गणेश जी महाराज माता गौरी जी को शुद्ध जल से स्नान कराएं। चार चार बार जल से स्नान कराइएगा। ओम पाद्योर्पाद्यं समर्पयामि, हस्तयोरर्घं समर्पयामि, मुखे आचमनीयं समर्पयामि, सर्वांगे सुस्नानीयं जलं समर्पयामि। ओम शुद्धबालः सर्वशुद्धबालो मणिभारस्याश्विनः श्वेतः श्वेताक्षोरुणस्ते रुद्राय पशुपतये कर्णायामावलब्धा रौद्रानभो रूपाः पार्जन्याः। श्री गणेशाम्बिकाभ्यां नमः। शुद्धोदक जल स्नानं समर्पयामि। मिलित पंचामृत से स्नान कराएं। एक एक बार गणेश जी महाराज माता गौरी जी को पंचामृत चढ़ाइएगा। ॐ पञ्चनद्यः सरस्वतीमपिहन्ति स्रोतसः सरस्वती तु पञ्चदासु श्रीगणेशाम्बिकाभ्यां नमः। मलित पंचामृत स्नानं समर्पयामि। पुनः शुद्धाचमनी जल चढ़ाइएगा। देवश्यत्वा सविदो श्री गणेशाम्बिकाभ्यां नमः। शुद्धोदक जल स्नानं समर्पयामि। वस्त्रोपवस्त्रम आपकी थाली में मौली कुसुम नाड़ा जो भी है उसमें से थोड़ा सा निकाल करके गणेश जी महाराज माता गौरी जी को वस्त्र पहनाए। ओम युवा सुवासा परवीतयागासौ श्रेयान् भवति जायमानः तन्वीरासः कवयोन्यन्ति स्वाद्यो मनसा देवयन्तः। श्री गणेशाम्बिकाभ्यां नमः। वस्त्रो वस्त्रं समर्पयामि। वस्त्रान्तेन यज्ञोपवीतं गणेश जी महाराज को जनेऊ पहनाइएगा। ओम यज्ञोपवीतं परमं पवित्रं प्रजापतिर्यत्सहजं पुरस्तादायुष्यमग्रं प्रतिमुच्च शुभ्रं यज्ञोपवीतं यज्ञोपवीतं समर्पयामि। एक बार जलाचमनी घुमा करके छोड़ दीजिएगा। जलाचमनीयं समर्पयामि। चंदन कुमकुम लगाइएगा। गणेश जी महाराज माता गौरी जी को चंदन लगाएं, कुमकुम लगाएं। ओम त्वां गंधर्वाय गणस्त्वां इन्द्रस्त्वां बृहस्पतिः त्वामोखदे सोमो राजा श्री गणेशाम्बिकाभ्यां नमः। चन्दगन्धनानुलेपनं समर्पयामि। कुमकुमं कामना दिव्यं कामनी कामसंभव कुमकुमेनार्चितो देव श्री गणेशाम्बिकाभ्यां नमः। कुमकुमानुलेपनं समर्पयामि। अलंकरणार्थे अक्षतान् अक्षत चढ़ाइएगा गणेश जी महाराज माता गौरी जी को। ओम अक्षन्यमे मदन्यव प्रिया श्री गणेशाम्बिकाभ्यां नमः। अलंकरणार्थे अक्षतान् समर्पयामि। पुष्पञ्च पुष्पमाल्यायां फूल दूबा बिलपत्र से गणेश जी महाराज माता गौरी जी का श्रृंगार कर देवे। ओम सेवंतिका बकुलजं भगपाडलाब्जय पुण्यं गजात करवल्वरसाल पुष्पै माल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभो श्री गणेशाम्बिकाभ्यां नमः। पुष्पं समर्पयामि। बिल्वपत्राणि नमो बिल्मिने च कवचने च नमो वर्मणे च परोदने च नमः गणेशाम्बिकाभ्यां नमः। बलपत्राणि समर्पयामि। दुर्वाङ्कुराणों काण्डात् काण्डात् परोरन्ते परुगः श्री गणेशाम्बिकाभ्यां नमः। दुर्वाङ्कुरान् समर्पयामि। नाना परिमल द्रव्यम हल्दी भोड़र गुलाल सिंदूर सभी सामग्री गणेश जी महाराज माता गौरी जी को चढ़ाइएगा। ओम हिरेव भोगैः परेतिबाहुञ्जाया हेतिं परिवादमानः श्री गणेशाम्बिकाभ्यां नमः। नाना परिमल द्रव्यं समर्पयामि। सुगंधि द्रव्य इत्र गणेश जी महाराज माता गौरी जी को चढ़ाएं। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीय श्री गणेशाम्बिकाभ्यां नमः। सुगंधिद्रव्यं समर्पयामि। नमो नमः। सुगंधिद्रव्यान्तेन धूप आघ्रापयामि। प्रत्यक्षकं दीपकं दर्शयामि। गणेश जी महाराज माता गौरी जी को धूप दीप का दर्श बता दीजिएगा। ओम वनस्पति रसोद्भूतो गंधाढ्यो गंध उत्तमा आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यतां मा। श्री गणेशाम्बिकाभ्यां नमः। धूपयाघ्रापयामि। प्रत्यक्षकं दीपकं दर्शयामि। नमो नमः। हस्तौ प्रक्षालनम एकाचमनी जल लेकर के हाथ धो लीजिएगा। हाथ धुलने के पश्चात गणेश जी महाराज माता गौरी जी को बड़े भाव से प्रेम से आनंद के साथ भोग लगाइएगा नैवेद्य का। ओम नाभ्यायासीदन्तरिक्षगुं शिष्णोद्योः समवर्ततो पद्भ्यां भूमृदशः श्री गणेशाम्बिकाभ्यां नमः। नैवेद्यं समर्पयामि। ग्रास मुद्रा दिखाइएगा। ओम प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, ओम समानाय स्वाहा, ओम उदानाय स्वाहा। जलाचमनी करिएगा। गणेश जी महाराज माता गौरी जी को 5 बार जल पिलाएं। ओम ब्रह्मणे नमः। मध्ये पानीयमुत्रा पोषणमस्त प्रक्षालनम मुख प्रक्षालनम आचमनीयम जलम समर्पयामि। करोद्वर्तकम चंदनम। अपने दोनों हाथों की अनामिका उंगली में चंदन लगा करके गणेश जी महाराज माता गौरी जी को चढ़ाइएगा। ओम अग्गुं सुनाते अग्गुं सो व्रजदां परुखा परो गन्धस्ते सोमवतु मदाय रसो अच्युतः। श्री गणेशाम्बिकाभ्यां नमः। करोद्वर्तकं चन्दनं समर्पयामि। नमो नमः। गणेश जी महाराज माता गौरी जी को फल चढ़ा दीजिएगा। ओम जाहा फल निर्जाय श्री गणेशाम्बिकाभ्याम नमः। ऋतुफलम समर्पयामि। तांबूल लौंग इलायची पान गणेश जी महाराज माता गौरी जी को चढ़ाएं। ओम जत्पुरुखेण श्री गणेशाम्बिकाभ्याम नमः। मुखे ते तांबूलम समर्पयामि। हिरण्येति द्रव्य दक्षिणायाम गणेश जी महाराज माता गौरी जी को दक्षिणा चढ़ा दीजिएगा। ओम जदत्तं जद्वरादानं जद्भूतं दक्षिणाः तदग्निर्वैश्वकर्मणः श्री गणेशाम्बिकाभ्यां नमः। व्यवहार प्रचलते न साधुगुण्यार्थे द्रव्य दक्षिणां समर्पयामि। आरारतक्यम एक आचमनी जल ले लीजिएगा। उसी एक आचमनी जल से गणेश जी महाराज की बड़े भाव से आरती उतारें। ओम कर्पूर गौरम करुणावतारम संसार सारम भुजगेन्द्रहारं सदावदन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। श्री गणेशाम्बिकाभ्यां नमः। जले नारार्धक्यम समर्पयामि। हाथ धो लीजिएगा। हाथ धुल करके अक्षत पुष्प ले लीजिएगा। ओम जद्नेन जद्नमय जंत देवास्थानि धर्माणि प्रथमान्यासन्नाते अनाकं महिमानः तदन्त यत्र पूर्वे साध्याः सन्ति दीपाः। हरि ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। ओम गणयम्बिकायै च विद्महे कर्मसिद्ध्यै च धीमहि तन्नो गौरी प्रचोदयात्। ओम नाना सुगन्ध पुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिमया देवा ग्रहणा परमेश्वर। श्री गणेशाम्बिकाभ्यां नमः। मंत्र पुष्पांजलिम समर्पयामि। अपने ऊपर से दोनों हाथों को घुमा करके प्रदक्षिणा करें। ओम यानि कानि च पापानि जन्मांतरकृतानि च सर्वाणि रक्षन्तो प्रदक्षिणायां पदे पदे। विशेष अर्घ्यम गणेश जी महाराज माता गौरी जी को विशेष अर्घ प्रदान करेंगे। आपके पास में कोई पात्र हो तो उसमें जल, अक्षत, पुष्प, दुर्वा और चंदन डाल करके गणेश जी महाराज माता गौरी जी को विशेष अर्घ प्रदान करेंगे। ओम रक्ष रक्ष गणाध्यक्ष रक्ष त्रैलोक्य रक्षक द्वे मातुर्कृपा सिंधो साढ़ मातुर्गज प्रभो। बोलिएगा ओम अनेन सफल अर्घेण फल दोस्तु वर दोस्तु सदा मम। गणेश जी महाराज की यहाँ से घुमा करके अपनी तरफ करके छोड़ देवे। श्री गणेशाम्बिकाभ्यां नमः। विशेष अर्घम समर्पयामि। अक्षत पुष्प ले लीजिएगा हाथ में। गणेश जी महाराज माता गौरी जी से क्षमा प्रार्थना करें। हे रिद्धि सिद्धि बुद्धि के दाता गजानन गणपति महाराज, आज पुनीत पावन पुरुषोत्तम मास में शिव रात्रि महोत्सव में हमने आपका पूजन किया। इस पूजन में किसी भी प्रकार से कोई कमी रही हो, तन से, मन से, धन से, धर्म से, क्रिया से, वाणी से, भाव से, भक्ति से, विनय से, विवेक से, उन सभी गलतियों को क्षमा करें और हमें आशीर्वाद प्रदान करें। ऐसे सुंदर भाव रखते हुए गणेश जी महाराज माता गौरी जी से क्षमा प्रार्थना करेंगे। ओम विघ्नेश्वराय वरदाय सुरप्रियाय लंबोदराय सकलाय जगद्धिताय श्रुतियज्ञ विभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। त्वं वैष्णवी शक्तिरनंत वीर्या विश्वस्य बीजं परमासिमाया सम्मोहितं देवि समस्तमेतत् मे प्रसन्ना भुवि मुक्तिः। गणेश पूजने कर्म यन्यूनमधिकं कृतं तेन सर्वेण सर्वात्मा प्रसन्नोऽस्तु सदा मम। श्री गणेशाम्बिकाभ्यां नमः। प्रार्थना पूर्वक अनंत कोटि फल प्राप्त्यर्थम नमस्कारान् समर्पयामि। बोलो गजानन गणपति महाराज की, गौरी मैया की। एक आचमनी जल घुमा करके छोड़ देवे। ओम अनेन कृतेन श्री गणेशाम्बिकयोः पूजन प्रियतान् नमः। पुनर्हस्ते जलमादाय अपने सीधे हाथ में एक आचमनी जल रखिएगा। ओम अस्य श्रीशु पंचाक्षर मंत्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः श्री सदाशिवो देवता ओमकारो बीजम नमः शक्ति शिवाय इति कीलकम। कहिएगा मम सांब सदाशिव पार्थवेश्वर रुद्र देवता प्रीत्यर्थे न्यासे च विनियोगः। छोड़ दीजिएगा सामने भगवान भोलेनाथ के। सभी माताएं हाथ जोड़ें, पुरुष वर्ग न्यास करेंगे, अपने अंगों से अपने हाथ को स्पर्श कराते जाएंगे। ओम ब्रह्म विष्णु रुद्र शिवभ्यो नमः शिरसि, ओम अनुष्टुप छंदोभ्यो नमः मुखे, ओम सदाशिव देवताभ्यो नमः हृदि, ओम आम बीजा नमः गुह्ये, हस्तौ प्रक्षाल्य। ह्रीं शक्तये नमः पादयोः, पैरों से लगाएं। क्रोम कीलका नमः सर्वांगेषु, हस्तौ प्रक्षाल्य। पुनः हाथ धो लीजिएगा। पुनः एक आचमनी जल रखेंगे हाथ में। भगवान भोलेनाथ के प्राण प्रतिष्ठा का विनियोग करें। ओम अस्य श्री प्राण प्रतिष्ठा मंत्रस्य ब्रह्म विष्णु रुद्रारस्य यजुः सामानि छन्दांसि क्रियामय वपुः प्राणाख्या देवता आम बीजम ह्रीं शक्ति क्रोम कीलकम। कहिएगा मम सांब सदाशिव पार्थवेश्वर रुद्र देव प्राण प्रतिष्ठापने विनियोगः। भगवान भोलेनाथ के समक्ष छोड़ दीजिएगा। एक बिल्वपत्र लीजिएगा। बिल्वपत्र लेकर के भगवान भोलेनाथ के अंगों से स्पर्श कराते जाएं। मन में ऐसे सुंदर भाव रखें कि भगवान भोलेनाथ की छवि के दर्शन हमें हो रहे हैं, भगवान के स्वरूप के दर्शन हो रहे हैं। उनके पूरे अंगों के दर्शन करते हुए बिल्वपत्र को अंगों से स्पर्श कराते जाएंगे। ओम ब्रह्म विष्णु रुद्र शिवो नमः शिरसि, ओम अनुष्टुप छंदोभ्यो नमः मुखे, ओम प्राणाख्य देवताभ्यो नमः हृदि, ओम आम बीजा नमः गुह्ये, ह्रीं शक्तये नमः पादयोः, क्रोम कीलका नमः सर्वांगेषु। वहीं छोड़ दीजिएगा बिल्वपत्र को। बाएं हाथ में अक्षत लें। सीधे हाथ से भगवान के ऊपर 2 2 4 4 दाने अक्षत के चढ़ाते जाएंगे। इस पार्थिव शिवलिंग में जीव प्राण 10 इंद्रियां 25 तत्व समाहित हों, ऐसे भाव से अक्षत चढ़ाएंगे। ओम आम ह्रीं क्रोम यम रम लम वम सम सम हम सः सो हम शिवस्य प्राणाय प्राणाः। ओम आम ह्रीं क्रोम यम रम लम वम सम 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 हम सः सो हम शिवस्य जीव्यस्थिताः। ओम आम ह्रीं क्रोम यम रम लम वम सम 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 हम सः सो हम शिवस्य सर्वेन्द्रियाणि वाङ् मनस्त्वक् चक्षुः श्रोत्र घ्राण जिह्वा प्राण पाद पायुपस्थानि यः गत्त सुखं चिरं तिष्ठन्तु स्वाहा। सब छोड़ दीजिएगा। भगवान भोलेनाथ के यहाँ 3 पुष्प रखिएगा। एक एक करके पुष्प चढ़ाएंगे। जब हम आवाहयामि स्थापयामि बोले तब। ओम भू पुरुषम सांब सदाशिव आवाहयामि, ओम भुवः पुरुषम सांब सदाशिव आवाहयामि, ओम स्वः पुरुषम सांब सदाशिव आवाहयामि स्थापयामि पूजयामि। पुनः अक्षत पुष्प लीजिएगा हाथ में। नंदीश्वर महाराज का आवाहन करें। ओम आयंगो प्रश्निक्रमे दशधन्मातरं पुरः पितरं च प्रियस्व। नंदीश्वराय नमः। ध्यानार्थे आवाहनार्थे अक्षत पुष्पाणं समर्पयामि। पुनः चावल फूल लीजिएगा। स्वामी कार्तिकेय भगवान का ध्यान आवाहन करें। ओम जदक्रन्दः प्रथमञ्जायमानोद्यन् समुद्रादुत्वा पुरीकातोसेनस्य वक्षा हरिणस्य बाहो उपस्तुत्यं महि जातन्ते। स्वामी कार्तिकेयाय नमः। ध्यानार्थे आवाहनार्थे आसनार्थे पूजनार्थे अक्षत पुष्पाणं समर्पयामि। पुनः अक्षत पुष्प लीजिएगा। वीरभद्र भगवान का आवाहन करें। ओम भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभ्रजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनो वीरभद्राय नमः। ध्यानार्थे आवाहनार्थे आसनार्थे पूजनार्थे अक्षत पुष्पाणं समर्पयामि। पुनः अक्षत पुष्प ले लीजिएगा। कुबेर भगवान का आवाहन करेंगे। ओम भयगुं सोम प्रते तव वनस्तनो प्रजावन्तः सचेमहे। कुबेराय नमः। ध्यानं ध्यानार्थे आवाहनार्थे आसनार्थे पूजनार्थे अक्षत पुष्पाणं समर्पयामि। पुनः अक्षत पुष्प ले लीजिएगा। कीर्तिमुख भगवान का आवाहन करेंगे। ओम ओजश्च मे सहश्च मे आत्मा च मे तनोश्च मे सर्व च मे परम च मे ज्ञानि च मे स्थिति च मे मरोगति च मे शरीराणि च मे आयुश्च मे जरा च मे जतेन कल्पन्तां वा। कीर्तिमुखाय नमः। ध्यानं ध्यानार्थे आवाहनार्थे आसनार्थे पूजनार्थे अक्षत पुष्पाणं समर्पयामि। पुनः अक्षत पुष्प ले लीजिएगा। नागराज भगवान का आवाहन करेंगे। ओम नमोऽस्तु सर्पेभ्यो जे के च पृथिवी मनुजे अंतरिक्षे जे दिवितेभ्यः सर्वेभ्यो नमः। नागराजाय नमः। ध्यानं ध्यानार्थे आवाहनार्थे आसनार्थे पूजनार्थे अक्षत पुष्पाणं समर्पयामि। पुनः अक्षत पुष्प ले लीजिएगा। असंख्य रुद्र भगवान भोलेनाथ के सभी गणों का आवाहन करें, ध्यान करें। ओम असंख्याता सहस्राणि रुद्राणि भूम्यां माते खागुं सहस्रयोजने सांब सदाशिव रुद्र सर्वगणेभ्यो नमः। ध्यानं ध्यानार्थे आवाहनार्थे आसनार्थे पूजनार्थे अक्षत पुष्पाणं समर्पयामि। हाथ जोड़ लीजिएगा। भगवान भोलेनाथ से प्रार्थना करें, हे देवाधिदेव महादेव, आप जहाँ कहीं भी हो हमारी इस मिट्टी की पार्थिव शिवलिंग में आकर के विराजमान हो जाएं। हमारे द्वारा जो पूजन अभिषेक किया जाएगा उसे स्वीकार करें। ऐसे सुंदर भाव से भगवान से क्षमा प्रार्थना करते हुए उनसे प्रार्थना करें। ॐ स्वामे सर्वजगन्नाथ यावत् पूजावशानिक तावत् त्वं प्रीतिभावेन लिंगेस्मिन् सन्निधिं कुरु। अपने दोनों हाथों को परात से स्पर्श करें, पटे से स्पर्श करके भगवान भोलेनाथ की प्रतिष्ठा कर दीजिएगा। ओम अस्यै प्राणा प्रतिष्ठन्तु, अस्यै प्राणा चरन्तु च, अस्यै दैवत्वमर्चायै मामयेति कश्चन। सांब सदाशिव रुद्रदेवताभ्यो नमः। सुप्रतिष्ठिता वरदो भवो स्वागतो वरदो भवो। बोलो भोलेनाथ भगवान की जय। आइएगा बड़े भाव से प्रेम से भगवान भोलेनाथ को शुद्ध जल से स्नान कराएं। ओम शुद्धबालः सर्वशुद्धबालो मणिबालस्त्याश्विनाः सेतः सेताक्षोरुणस्ते रुद्राय वदवदये गणाजामाय वरदारोद्रा नमो रूपाः पार्जन्याः। सांब सदाशिवाय नमः। शुद्धोदक जल स्नानं समर्पयामि। पयः स्नानं दूध से स्नान कराइएगा। ओम पयः पृथिव्यां पयोकधीकुपयो दिव्यन्तरिक्षे पयोदाः पयस्वतीः सांब सदाशिवाय नमः। पयः स्नानं समर्पयामि। उपरान्तेन सांब सदाशिव रुद्रदेवताभ्यो नमः। पयः उपरान्तेन शुद्धोदक जल स्नानं पुनः शुद्ध जल से स्नान कराएं। ओम उपास्मै गायता नरः पौमाना इन्दवे अभिदेवान्। सांब सदाशिवाय नमो नमः। दधि स्नानं दही से स्नान कराइएगा भगवान भोलेनाथ को। ओम दधिक्रावणो सांब सदाशिव रुद्रदेवताभ्यो नमः। दधि स्नानं समर्पयामि। पुनः शुद्ध जल से स्नान कराइएगा। ओम इमं मे वरुणश्रुति अवमध्या च वर्णयात्वा मम दुरासके। सांब सदाशिवाय नमः। शुद्धोदक जल स्नानं समर्पयामि। घृत स्नानं भगवान भोलेनाथ को घी से स्नान कराएं। ओम घृतं मे मिक्षे घृतमस्य योनिघृते श्रितो घृतं पश्यताम अनुपदमावादव स्वाहा घृतं प्रवक्षीयम्। सांब सदाशिव रुद्रदेवताभ्यो नमो नमः। घृत स्नानं समर्पयामि। पुनः शुद्ध जल से स्नान करा दीजिएगा। ओम देवस्य त्वा सवितुः प्रसवे सांब सदाशिवाय नमः। शुद्धोदक जल स्नानं समर्पयामि। मधु स्नानं शहद से स्नान कराइएगा। ओम मधुपातारितायते मधुचरन्ति सिन्धवः माध्वीर्णः सन्तोकतीः मधुरक्तमधोकसो मधुमत्पातिमको रजः मधुजोरुदनः मधुमानो परमधुमानतुदोर्जामामीकामो भवन्तु नः। सांब सदाशिव रुद्रदेवताभ्यो नमः। मधु स्नानं समर्पयामि। पुनः शुद्ध जल से स्नान कराएं। ओम उपास्मै गायता नरः पौमाना इन्दवे अभिदेवान्। सांब सदाशिवाय नमः। शुद्धोदक जल स्नानं समर्पयामि। शर्करा स्नानं शक्कर से स्नान कराइएगा भगवान भोलेनाथ को। ओम अपागोर समुद्वय सगो सूर्ये संदको समाहितं मा अपागोर सयोर स्तंभो गृहाणमुत्तमुपयाम गृहीतो दुष्टं गृह्णां मे कते यो निरिन्द्राय त्वा दुष्टतमं मा। सांब सदाशिव रुद्रदेवताभ्यो नमः। शर्करा स्नानं समर्पयामि। शर्करा स्नानान्तेन पुनः शुद्ध जल से स्नान कराइएगा। ओम इमं मे वरुणश्रुति हवमध्या च वर्णयात्वा सांब सदाशिवाय नमः। शुद्धोदक जल स्नानं समर्पयामि। पंचामृत स्नानं भगवान भोलेनाथ को पंचामृत से स्नान कराएं। ओम पंचनद्यः सरस्वतीमपयन्ति स्रोतसः सरस्वती तु पञ्चदातो देते भवत्सरितो। सांब सदाशिव रुद्रदेवताभ्यो नमः। मिलित पंचामृत स्नानं समर्पयामि। पुनः शुद्ध जल चढ़ाइएगा। ओम गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। सांब सदाशिवाय नमः। शुद्धोदक जल स्नानं समर्पयामि। गंधोदक स्नानं आपके पास में कोई पात्र हो उसमें चंदन डाल करके जल मिला करके भगवान भोलेनाथ को स्नान कराएं। ओम गंधर्वस्त्वा विश्वावसुः परिदधातु विश्वस्यारिष्टैर्यजमानस्य परिधिरस्यारग्निर्ड ईडितः। सांब सदाशिव रुद्रदेवताभ्यो नमः। गंधोदक स्नानं समर्पयामि। पुनः शुद्ध जल स्नान कराइएगा। दूध दही घी शक्कर सहित सब सामग्री दूर हो जाए, ऐसे भाव से स्नान कराएं। ओम शुद्धबालः सर्वशुद्धबालो मणिबालस्याश्विनाः सेतः सेताक्षोरुणस्तेन्द्राय वसुमतये कर्णाजापाय वलुप्तारुद्रानभो रूपा पाजन्याः सांब सदाशिवाय नमः। शुद्धोदक स्नानं समर्पयामि। एक पुष्प में सभी प्रकार के चंदन लगा करके अक्षत लेकर के भगवान भोलेनाथ को अर्पित कर दीजिएगा। ओम गंधद्वारां दुरादर्शां नृत्यपुष्टां करीषिणीं सर्वभूतानां दामि होमपहे श्रेयो सांब सदाशिवाय नमो नमः। गंधाक्षतपुष्पाणं समर्पयामि। गंधपुष्प धूप दीप का आदर्श बता दीजिएगा। ओम वनस्पति रसोद्भूतो गंधाढ्यो गंधोत्तमा सर्वदेवानां धूपोऽयं प्रतिगृह्यता। उपरांतेन हस्तौ प्रक्षालनम। हाथ धो लीजिएगा। हाथ धुल करके भगवान भोलेनाथ को भोग लगाएं। ओम अन्नपतेन्न शनोदयनमीपसस्मिनः प्रविदातारन्तारिगोर्जन्नो देहि दिपदे जातकपादे सांब सदाशिवाय नमो नमः। नैवेद्यं समर्पयामि। नैवेद्यान्तेन ग्रासमुद्रायां प्रदर्शयेत। ग्रासमुद्रावताय ओम प्राणाय ओम अपानाय ओम व्यानाय ओम समानाय ओम उदानाय जलाचमनी करिएगा। ओम ब्रह्मणे नमः। मध्ये पानीयमुत्रा पोषणमस् प्रक्षालनमुख प्रक्षालनम आचमनीयं जलं समर्पयामि। नमस्कारान् प्रार्थयेत। अक्षत पुष्प ले लीजिएगा। भगवान भोलेनाथ से क्षमा प्रार्थना करें। ओम नमः संभवाय च मयो भवाय च नमः शंकराय च मस्कराय च नमः शिवाय च शिवतराय च सांब सदाशिव रुद्रदेवताभ्यो नमो नमः। क्षमा प्रार्थना पूर्वक नमस्कारान् समर्पयामि। एक आचमनी जल छोड़ें। ओम अनेन कृतेन सांब सदाशिव रुद्रदेवता पूजन प्रियतान् नमो बोलो भोलेनाथ भगवान की। उत्तरेण रमाल्यम विसृज्य भगवान भोलेनाथ के यहाँ से एक पुष्प उठा लीजिएगा। नेत्रों से लगाएं, हृदय से लगा लीजिएगा। उत्तर दिशा में नीचे छोड़ देवें। हाथ धो लीजिएगा। हाथ धुल करके पुनः एक नए पुष्प में गंधाक्षत लगा करके भगवान भोलेनाथ को अर्पित कर देवें। ओम गंधद्वारां दुरादर्शां नृत्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां सदाशिव रुद्रदेवताभ्यो नमः। नवीन पुष्पं गंधाक्षतं समर्पयामि। बोलो भोलेनाथ भगवान की। न्यासं कुर्यात्। सभी माताएं हाथ जोड़ें। पुरुष वर्ग सभी न्यास करेंगे, अपने अंगों से स्पर्श करेंगे। ओम मनोज्योतिर्जुगतामाजस्य हृदयाय नमः। अपने हृदय से स्पर्श करें। ओम अबोधग्निः समिदाजनानां प्रतिदेन प्रभानवस्तेनागमच्छों स्वाहा मूर्धानन्द्यवो वरदन् प्रतिव्यापैस्वानरमृतया जातमुनिम्माकविगुं सम्राजमतिधञ्जनानामासन्नापात्राञ्जलयन्त देवा। ओम सखायैव घटों ब्रह्माणिते परमणाक्षादयामि सोमस्वाराजामृतेनानुवस्तामारोर्वरीयो वरुणस्ते करोति यन्तन्त्वानुदेवा वदन्तो कवचाय हों विश्वातश्चक्षुरुतविश्वतो मुखो सम्बाहुभ्यां दमनि सम्पततेर्ध्यावा भूमि जनयन्त देव एकहां नेतत्राय वो घटों मानस्तोकेतन हेमानयायुखिमानो गोखुमानो स्वे गुरीर्कः मानो वीरानुद्रभामिनो अस्त्राय फट। एक आचमनी जल लेकर के हाथ धो लें। हाथ जोड़ करके भगवान भोलेनाथ से अनुमति लें कि हे देवादिदेव महादेव, हम आपका अभिषेक करेंगे, आप इसे स्वीकार करें, हमारी सभी मनोकामना पूरी करें। हाथ जोड़ करके प्रार्थना करें। ओम ध्याये नित्यं महेशं रजतगर्णिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमरवराभीतिहस्तं परमासीनं समन्तात् स्तुतमुरगणैर्व्याघ्रकृत्यं वसानं विषवाद्यं विश्ववन्द्यं निकलवयहनं। बोलो भोलेनाथ भगवान की। अभिषेक पात्रं पूजयेत। आपके पास में जो भी पात्र हो अभिषेक करने वाला, पीतल का, चांदी का, उसमें चंदन लगाइएगा। स्टील का पात्र हो तो उसमें अक्षत लगाएं, चंदन लगाएं, पुष्प चढ़ाएं। और ताम्र पात्र में दूध दही का प्रयोग ना करें, उसमें दूध ना डालें। पीतल के, चांदी के या स्टील के पात्र से भगवान भोलेनाथ का अभिषेक करेंगे। सबसे पहले जो आपने दूध में गुड़ सामग्री डाली है या शक्कर डाला है, अपनी मनवांछित कामना के भाव से बाबा से प्रार्थना करते हुए दूध में गुड़ या शक्कर डाला हुआ समर्पित करेंगे, अभिषेक करेंगे। हरि ओम भू ओम भुव ओम स्वः ओम नमस्ते रुद्रमन्यव उतोतैकवे नमः बाहुयामुदते नमः जाते रुद्रशिवातनूरघोरा पापकासिनी दयानस्तन्वासन्तमया जामि कुङ्गिरिसन्तहस्ते मृगस्तवे शिवाङ्कृतां कुर्माय पुंसेः मृगं जगदासवेन वसात्वाग्रि साक्षापदामसि यथा नः स्रवचक्षमुखं सुमना सतोऽद्यवोचत् भक्ता प्रथमो तेभ्यो विकको अहि स्रवाञ्जं मयं स्रवाच जातु धान्यो जय चैनगुरुद्रा अभितो दुर्ताः सदृशो वैखागो हेणी महेयसौ जो बसपतिनीलग्रीवो विलोहितः उतैनं गोपादृशन्न दृशन्नोदार्यः सदृष्टो मणियातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षामि लोके यथो जय सद्वानो हन्तेभ्यो करन्नमः जाच्यतेस्तैवः पराता भगवो पपचन्द्रो कपर्दनो वशल्यो माणवान् उतोने सन्नस्याय खव्या वरुष्णकङ्गिः जाते हेतर्मे दुष्टवहस्ते भूवते तनोतयास्मानुसुतुक्मया परिभुजो परिते धन्वनो हेत्यस्मां अथो ज एकोदिष्टवारे स्वर्णदेहितं श्रीशल्यानां मुखा शिवो नः सुमना भव नमस्ते आयुधाय नादताय दृष्टविभाभ्यामुत्ते नमो भाव्यां तव धर्मने मानो महान्तमतमानो अर्वकं मानुक्षन्तमानुक्षतं मानोपदीः पितरमोदमातरं मानः गोकुमानो स्वे गुरीरिकः मानो वीरानुद्रभामनोपधीरविग्वन्तः सदविद्वा हवामहे नमः सम्भवाय च मयो भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवधराय च त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं वारुवारुगमन्द्रान् हरिः ओं मायों स्वस्ति न इन्द्रो वृतश्रवाः स्वस्ति नः पूषा स्ववेदाः स्वस्ति नस्तारक्षो रश्मिभिः स्वस्ति नो बृहस्पतिर्दधातु पयः पृथिव्यां पयो कधीकुपयो दिव्यन्तरिक्षे पयोदाः पयस्वतीः प्रदिशः विष्णोः सूर्यशिवशो ध्रुवोऽसि वैष्णववश विष्णवे त्वा ॐ अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिदेवतेन्द्रो देवता वरुणो देवतां सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो भवे भवे नाथ भवे भवस्वां भवोद्वाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कल्पकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रवत्नाय नमः मनोन्मनाय नमः अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः ईशाना सर्वविद्यानां ईश्वरा सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो मां शिवो नामास्यदिस्ते पिता नमस्ते अस्तु मामाय पुंसेः निवर्तयाम्यायुखेन्नाद्याय सुप्रजास्ता सुवीर्याय ओमस्मानि देव सवितर्दुरितानि परासवो चर्मतरन्तर्णया सवोजोः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिरेव शान्तिः सामा शान्तिरेति ॐ सर्वे खाम्बा एक वेदाना गुङ्रसोजसां सर्वे खामे वैनमे तद्वेदाना गुङ्रसेना विकिन् ॐ शान्तिः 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 सुशान्तरभवतु सर्वारिष्टशान्तरभवतु सकल उपद्रव सुशान्तरभवतु अविघ्नमस्तु साम्ब सदा शिवार्पणमस्तु। बोलो भोलेनाथ भगवान की हर हर महादेव शंभो। एक आचमनी जल रखिएगा। ओम अनेन कृतेन श्री भवानी शंकर महारुद्र देवताः अभिषेक कर्मणाः प्रियंता नमः सांब सदा शिवार्पणमस्तु। सभी माताएं हाथ जोड़े पुरुष वर्ग न्यास करेंगे। ओम त्र्यंबकम हृदयाय नमः यजामहे सरसे स्वाहा सुगंधम पुष्टिवर्धनम सकाय कटोरवारकमन्धान कवचाय होम मृत्युर्मोक्षी निदत्राय मावृतात् अस्त्राय फट। हाथ धो लीजिएगा। हाथ धुल करके हाथ जोड़े, भगवान भोलेनाथ से क्षमा प्रार्थना करें। ओम करचरण कृतं वा कायजं कर्मजं वा श्रवणनिर्जं वा मानसं वा अपराधं विहितमविहितं वा सर्वमेतच्छमस्व। श्री महादेव शंभो बोलो भोलेनाथ भगवान की। आइएगा उत्तर पूजन करेंगे। भगवान भोलेनाथ को शुद्ध जल से स्नान कराएं। ओम शुद्धबालः सर्वशुद्धबालो मणिबालस्याश्विनाः सेतः सेताक्षो शुद्धोदक जल स्नानं समर्पयामि। भगवान भोलेनाथ को वस्त्र पहनाइएगा। ओम युवा सुवासा परवीतयागासो श्रेयान् भोधियायमानः तन्धीरासः सांब सदा शिवाय नमो नमः। वस्त्रोपवस्त्रं समर्पयामि। यज्ञोपवीतम भगवान भोलेनाथ को जनेऊ पहनाएंगे। वस्त्र धारण कराने के पश्चात ओम यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यस्सहजं पुरस्तादायुष्यमग्रं प्रतिमुच्चशुक्रं यज्ञोपवीतं सांब सदा शिवाय नमो नमः। यज्ञोपवीतं समर्पयामि। एकाचमनी जल छोड़िएगा, जलाचमनीयं समर्पयामि। भगवान भोलेनाथ को चंदन लगाएं, सभी गणों को चंदन लगाएं, भस्म का लेपन करें। ओम त्वांगंधर्वाय कनस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखदे सोमो राजा सांब सदा शिवाय नमो नमः। चंदगंधनानुलेपनम भस्मानुलेपनम मां त्रायुखञ्जमदग्नेः कस्यपसद्रायुखं मा च देवे क्षुद्रायुखं तन्नो अक्षत चढ़ाइएगा। सांब सदा शिवाय नमः। अलंकरणार्थे अक्षतान् समर्पयामि। पुष्प दुर्वा बिलपत्र भगवान भोलेनाथ को अर्पित करेंगे। ग्यारह अक्षत जो आपने 11 अक्षत रखे हैं, वो 11 अक्षत भगवान भोलेनाथ को समर्पित करेंगे और भगवान शिव से अपने मन का भाव कहकर समर्पित करेंगे। श्री शिवाय नमस्तुभ्यं। ओम क्षन्नमीम दन्त्यव प्रियादोकतोस्तोकतसुवानवो प्राणविषयामतिदोजामन्द्रते हरि। कनेर का पुष्प समर्पित करेंगे बाबा देवादिदेव महादेव से अपने मन का भाव कहे। ओम खदेहि प्रतिबोधत्वामध्वपतेः प्रतोपरेः यद्वायुवासाद्विविरुधः पारष्टवः। बेलपत्री भगवान देवादिदेव महादेव को अपने मन का भाव कहे समर्पित करेंगे। ओम नमो बिल्वने जगवचने च नमो परमणे च परोदने च नमो धृताय च सदसेनाय च नमो दन्तव्याय च हनन्याय च। शमी पत्र बाबा देवादिदेव महादेव को बड़े भावों से समर्पित करें। ओम सन्नो देवी रविषयापो भवन्तु पीतये रञ्जोरवद्रवन्तु नः। शिवाय नमो नमः। पुष्पं समर्पयामि। पुष्पमाल्यायां दुर्वांकुरान् बिल्वपत्राणं शमीपत्राणं समर्पयामि। भगवान भोलेनाथ को दुर्वा चढ़ाएं। ओम कांडात् कांडात् तरोरन्ते वरुगः वरुगस्वरीयेवानो दुर्वे नाना परिमल द्रव्यम अबीर गुलाल भगवान भोलेनाथ को अर्पित करेंगे। ओम अहिरिव भोगैः प्रजेतिवाहं जाया हेत्यं परिवादमानः स्तगनो स्वावयुनान विद्वान् सांब सदा शिवाय नमो नमः। नाना परिमल द्रव्यं समर्पयामि। नाना परिमल द्रव्यांतेन सुगंधि द्रव्य भगवान भोलेनाथ को इत्र अर्पित करें। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं मारुवारुकमेव वन्दनान् सांब सदा शिवाय नमः। सुगंधि द्रव्यं समर्पयामि। भगवान भोलेनाथ को धूप दीप का दृश्य बताएंगे। ओम धूरसि दूर धूर्वन्तं धूर्वतं योऽस्मान् धूर्वतितं धूर्वयं वयं धूर्वा महादेवानामसि वनितमकं सन्नितमं पवृतमं दुष्टतमं देवहूतमं। धूपयाघ्रापयामि। प्रत्यक्षकं दीपकं दर्शयामि। हस्तौ प्रक्षालनं, हाथ धो लीजिएगा। भगवान भोलेनाथ को भोग लगाएं। ओम नाभ्यायासीतन्तरक्षकं श्रीष्णो देवो समवर्ततो पृथिव्याम्भो मृदशः सांब सदा शिवाय नमः। नैवेद्यं समर्पयामि। ग्रासमुद्रा बताइएगा। प्राणाय ओम पानाय ओम व्यानाय ओम समानाय ओम उदानाय जलाच। आचमनी करिएगा, भगवान भोलेनाथ को 5 बार जल पिलाएं। ओम ब्रह्मणे नमः। मध्ये पानीयमुत्रापोष्णमत् प्रक्षालनम प्रक्षालनम आचमनीयम जलम समर्पयामि। अपने दोनों हाथों की अनामिका अंगुली में चंदन लगा करके भगवान भोलेनाथ को अर्पित करेंगे। ओम सिंचन्ति परिखिंचन्ति सिंचन्ति पुनन्ति च सुरायै विब्रुवै मदे किन्तवो वदति किन्तवः। सांब सदा शिवाय नमः। करोद्वर्धकम चंदनम समर्पयामि। भगवान भोलेनाथ को फल अर्पित कर दीजिएगा। जाहा फल निर्जाय फला भुक्वा चुपणिः बृहस्पति प्रसूस्तास्तानो वञ्चन्त्वकुं। सांब सदा शिवाय नमः। ऋतुफलम समर्पयामि। लौंग लाइची पान भगवान भोलेनाथ को अर्पित करें। ओम जत्पुरुषेण हविखा देवा जिन्मतन्वतो वसन्तो स्यासीदाजम्बुद्वः। सांब सदा शिवाय नमः। तांबूलम समर्पयामि। द्रव्य दक्षिणा चढ़ाइएगा भगवान भोलेनाथ को। ओम जदत्तं जत्प्रादानं जत्भूतं चास्य दक्षिणाः तद्गर्वेषु कर्मणः। सांब सदा शिवाय नमो नमः। हिरण्येति व्यवहार प्रचलतेन साधुगुण्यार्थे द्रव्य दक्षिणायां समर्पयामि। अक्षत पुष्प ले लीजिएगा हाथ में। भगवान भोलेनाथ देवादिदेव महादेव से क्षमा प्रार्थना करें। हे भगवान भोलेनाथ, आज हमने पुरुषोत्तम मास की पावन शिवरात्रि पर्व में सायंकालीन वेला प्रदोषकालीन वेला में आपका अभिषेक पूजन अर्चन किया। इसमें किसी भी प्रकार से कोई कमियां रही हो, त्रुटियां हुई हो, गलतियां हुई हो, उन्हें क्षमा करें। हमें आशीर्वाद प्रदान करें। घर में परिवार में सुख शांति समृद्धि प्रदान करें। ऐसे सुंदर भाव से क्षमा प्रार्थना करिएगा। ओम कर चरण कृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा अपराधं विहितमविहितं वा सर्वमेतच्छमस्व। जय जय करुणाब्धे श्री महादेव शंभो। सांब सदा शिवाय नमः। प्रार्थना पूर्वक अनंत कोटि फल प्राप्त्यर्थम नमस्कारान् समर्पयामि। एक आचमनी जल छोड़ेंगे। ओम अनेन कृतेन सांब सदा शिव रुद्र देवता पूजन प्रियतान् नमः। बोलो भोलेनाथ भगवान की। हर हर श्री शिवाय नमस्तुभ्यम्। आरती का दीपक प्रज्वलित करें। एक दीपक तो आपने लगा कर रखा है, एक दीपक आरती का प्रज्वलित करेंगे। अपने स्थान पर खड़े होंगे सभी लोग। भगवान देवाधिदेव महादेव की पुरुषोत्तम मास अधिक मास के पवित्र अवसर पर इस पवित्र शिवरात्रि महोत्सव की पूजन में आरती करेंगे और बड़े भाव से बाबा भोलेनाथ को रिझाएंगे। अपना दीपक प्रज्वलित कर ले। जलाचमनी करिएगा। एक फूल में गंधाक्षत लगा करके थाली में चढ़ाएं। ओम जले ज्वाला थले ज्वाला ज्वाला पर्वत मस्तके त्रैलोक्य व्यापनी ज्वाला ज्वाला देवी ज्वाला मालिन्यै नमः। सर्वोपचारार्थे जलगंधाक्षत पुष्पाणं समर्पयामि। सभी लोग बड़े भाव से प्रेम से भगवान भोलेनाथ की आरती गाएंगे। ओम चंद्रमा मनसो जातचक्षोः सूर्यो श्रोत्राद्वायश्च प्राणश्च मुखादग्निरजायत। जय शिव ओंकारा भोले भज शिव ओंकारा। ब्रह्मा विष्णु सदा शिव भोले भोलेनाथ महाशिव अर्धाग्नि धारा। ओम हरे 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 महादेव। एकानन चतुरानन पंचानन राजे भोले पंचानन राजे। हंसासने गरुड़ासन हंसासने गरुड़ासने वृषवाहन साजे। ओम हरे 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 महादेव। दो भुज चार चतुर्भुज दस बुति अति सोहे भोले दस भुज अति सोहे। तीनों रूप निरखता भोले जी का रूप निरखता त्रिभुवन जन मोहे। ओ हरे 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 महादेव। अक्षमाला वनमाला मुंडमाला धारी भोले मुंडमाला धारी त्रिपुरारी कंसारे त्रिपुरारी कंसारे करमाला धारी ओम हर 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 महादेव। श्वेतांबर पीतांबर बागांबर अंगे भोले बागांबर अंगे सनकादिक गरुड़ादिक सनकादिक गरुड़ादिक भूतादिक संगे ओम हर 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 महादेव। कर के मद कमंडल चक्र त्रिशूल धरता भोले चक्र त्रिशूल धरता जग करता जग हरता जग करता जग हरता जग पालन करता ओम हर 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 महादेव। ब्रह्मा विष्णु सदा शिव जानत अविवेका भोले जानत अविवेका प्रणय अक्षर के माते ओम अक्षर के माते ये तीनों एका ओम हर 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 महादेव। काशी में विश्वनाथ विराजे नंदी ब्रह्मचारी भोले नंदी ब्रह्मचारी नित्य उठ दर्शन पावत रुचि रुचि भोग लगावत महिमा तिवारी ओम हर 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 महादेव। त्रिगुणी स्वामी जी की आरती जो कोई नर गावे बोले जो कोई नर गावे कहती शिवानंद स्वामी जपत हरा हर स्वामी सुख संपत्ति पावे ओम हर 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 महादेव। जय शिव ओंकारा बोले भज शिव ओंकारा बोले पार्वती का प्यारा बोले ऊपर जलधारा बोले ओढ़े मृगचाला बोले भांग पियन वाला बोले तीन नयन वाला बोले एक नयन वाला बोले भक्तन प्रतिपाला बोले मैं को यम प्यासा ब्रह्मा विष्णु सदा शिव बोले भोलेनाथ महाशिव हर रंगे दाना ओम हर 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 महादेव। कर्पूर गौरम कर्णाभूतारम संसार सारम भुजगेन्द्रियार सदा वसन्तं हृदय भवं भवानी सहितं नमामि अच्युतं केशवं राम नारायणं कृष्णामोदरं वासुदेवं हरे श्रीधरं माधवं गोपिकावन्दं जानकी नायकं श्रीरामचन्द्रं हरे हरे राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे हरे। बोलो भोलेनाथ भगवान की। जलाचमनी कर दीजिएगा, थाली नीचे रख दें। जलाचमनी करने के पश्चात हाथ धुल करके अक्षत पुष्प ले लीजिएगा। ओम जलेन शीतलीकरणं पुष्पै देवाय वन्दनं मा मन्त्रपुष्पाञ्जलं हरिः ओम जद्नेन जद्नमय जन्त देवास्तानि धर्माणि प्रथमान्यासन्ना महिमानः सजन्त यत्र पूर्वे शाद्याः सन्ति देवाः। ॐ राजाधिराजाय प्रसह्य साहिने नमो वयं वैश्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वैश्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः। ॐ स्वस्ति साम्राज्यं भोज्यं सौराज्यं वैराज्यं पारमेष्ठ्यं राज्यं महाराज्यमाधिपत्यमयं समन्तपर्यायै शात सार्वभौमः सार्वायुक्यान्तार्धात् परार्धात् पृथिव्यै समुद्रपर्यन्ताय एकराणिति तदप्यै शशिलोको विगितो मरुतः परिवेष्टारो मरुतस्यावसंग्रही आवीक्षितस्य कामप्रे विश्वे देवा सवासद इति। ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो रमति सम्पतत्रैर्द्या वा भूमे जनयन् देव एकः। हरिः ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि। हरिः ॐ गणयम्बिकायै च विद्महे कर्मसिद्ध्यै च धीमहि। हरिः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि। ॐ नानासुगन्धपुष्पाणि यथा कालोद्भवानि च ग्रहाण परमेश्वर सुजसि सुमंगल सुमन लिए भोले भक्त खड़े तेरे द्वार पुष्पांजलि अर्पण करे प्रभु आप करो स्वीकार। सांब सदा शिव रुद्र देवताभ्यो चरण कमलेषु क्षमा पूर्वक वेदोक्त मंत्र पुष्पांजलिं समर्पयामि। अपने स्थान पर आदि परिक्रमा कर ले। ओम यानि कानि च पापानि जन्मांतरकृतानि च तानि सर्वाणि नश्यन्तो प्रदक्षिणायाम। बोलियो मापति महादेव की, धर्म की, अधर्म का, प्राणियों में विश्व का, गौ माता की, भारत माता की, सत्य सनातन धर्म की, आज के आनंद की, परमानंद की, सदगुरुदेव भगवान की, अपने अपने गुरु माता पिता की। हर हर महादेव। श्री शिवाय नमस्तुभ्यं। अपने अपने स्थान पर विराजमान हो जाएं। श्री शिवाय नमस्तुभ्याम। सभी शिव भक्तों को बहुत बहुत बधाइयां। अक्षत पुष्प ले लीजिएगा, भगवान भोलेनाथ से क्षमा प्रार्थना करें। ओम अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमति मां मत्वा पापोऽहं पापकर्माहं पापात्मना पापसंभव। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर। गतं दुःखं गतं पापं गतं दारिद्र्यमेव च। सांब सदा शिवाय नमः। क्षमा प्रार्थना पूर्वक नमस्कारान समर्पयामि। भगवान भोलेनाथ के यहाँ छोड़ दीजिएगा। पुनः बाएं हाथ में अक्षत लेकर के सीधे हाथ से भगवान भोलेनाथ के ऊपर चढ़ाएंगे। भगवान भोलेनाथ का विसर्जन करें। ओम यान्तु देवगणा सर्वे पूजा मादाय मामिकीम इष्टकामार्थ सिद्ध्यर्थम पुनरा गच्छ गच्छ सुरश्रेष्ठ स्वस्थाने परमेश्वरो इष्टकामार्थ सिद्ध्यर्थम पुनरा। सब चढ़ा दीजिएगा, परात को हिला दीजिएगा। हरो महेश्वरश्चैव शूलपाणि पिनाकधृक्शिवः पशुपतिश्चैव महादेव शिव कैलासवासी कैलास गच्छत पुनर्वृत्तिका भव। बोलो भोलेनाथ भगवान की। आज अधिक मास पुरुषोत्तम मास के इस पवित्र पावन अवसर पर भगवान देवाधिदेव महादेव अपन सभी के घरों में आकर विराजमान हुए। सुंदर पार्थिव पूजन हुआ। भगवान शिव की कृपा से ये पार्थिव पूजन आप और हमारे जीवन में सुख समृद्धि वैभव लेकर आए। मन की कामना कर कर बाबा देवाधिदेव महादेव से 5 बार श्री शिवाय नमस्तुभ्यम कहें और अपने मन का जो भी भाव से अपने पूजन किया है शिव जी से प्रार्थना करें, मेरी वो पूजन स्वीकार करें। बाद में जिस भाव से आप एक बेलपत्र चावल का एक दाना जो भाव कर कर रहें रखें, वो अपने घर में रख सकते हैं। भगवान देवाधिदेव महादेव का जरूरी नहीं कि कहीं बड़े नदी तालाब सरोवर में जाकर विसर्जन करें, अपने घर में पानी भरकर उसमें भी विसर्जन कर सकते हैं और पास में अगर कोई जलाशय है तो वहां भी विसर्जन कर सकते हैं। भाव से 5 बार श्री शिवाय नमस्तुभ्यम का स्मरण करेंगे। श्री शिवाय नमस्तुभ्यम, श्री शिवाय नमस्तुभ्यम, श्री शिवाय नमस्तुभ्यम, श्री शिवाय नमस्तुभ्यम, श्री शिवाय नमस्तुभ्यम। सभी के जीवन में सुख समृद्धि वैभव लक्ष्मी धन संपदा सदा विराजमान हो। बाबा सभी की गोदों को भरकर रखें, सभी की जेबों को भरकर रखें और सब पर कृपा करते रहें। भाव से ये सुंदर अभिषेक अधिक मास का जो 3 वर्ष में एक बार आता है, उसमें ये पूर्ण अभिषेक का आनंद लिया आप और हमने किया। अब बाबा को नमन करते हुए बड़े प्रेम से हार हार महादेव। इस अभिषेक में इस वर्ष उत्तर प्रदेश सरकार के परिवहन मंत्री माननीय श्री दयाशंकर जी भी अपनी माताजी के साथ, भाई के साथ, बहुओं के साथ, सभी परिवारजन के साथ में बैठकर अभिषेक किया और आप और हमने भी अपने घरों में रहकर अभिषेक किया। बाबा देव अधिदेव महादेव आपके भंडार भर के रखे, सब कार्य सफल करे। श्री शिवाय, श्री शिवाय, श्री शिवाय। अपनी एक बेलपत्र, चावल का दाना जो आपको बाबा से लेना है दिल से मांग कर लेना और बाद में भगवान शंकर के शिवलिंग को विसर्जन करिएगा। शंभू।